अथ चतुर्थोऽध्यायः। अथ भगवतः विश्वरूपादिवर्णनम्। देवशर्मोवाच श्रीवेङ्कटेशमधुस्वामिन् प्रणतार्तिप्रणाशन ज्ञानानन्ददया पूर्णविज्ञापनमिदं शृणु। यन्मुखं ब्रह्मजनकं यद्बाहु क्षत्रकारणे यदूरूप्यां वैश्यकुलं पादाभ्यां सेवकोऽभवत्। शिरसोऽद्यौरबोध्यस्य सहस्रांशुश्च नेत्रजः मुखात् पुरन्दरोऽग्निश्च दिग्देवा श्रोत्रतो भवन्। सीतां सुर्मनसो जात प्राणाद्वायुरजायत अन्तरिक्षं नाभितो भूत्पद्भ्यां भूमिरजायत। यत्कोमलाङ्गैरभवन् भुवनानि चतुर्दश कोमलेनाभिकमले ब्रह्माण्डं ब्रह्मधिष्ठितम्। श्रियः पते कोऽपि जयेन्न मायां यया जनो मुह्यति वेदनार्तम्। तं निर्जितात्मानमनन्तमायिनं मायापहं त्वां शरणं प्रपद्ये। नमो तर्क्याय तर्क्याय सगुणाय गुणाय च नमोऽनन्तायान्तकाय वेद्यावेद्यस्वरूपिणे। सिद्धिप्रदस्त्वं किल देववर्य त्वत्प्रेरितोऽहं तव पादमाप्तः। त्वत्पादभक्तो बहिरन्तरात्मन् किमस्ति विज्ञाप्यमशेषसाक्षिणः। सुखं नृपालासुरदेवमुख्याः ब्रह्मादयस्ते पदपद्मसंश्रिताः। त्वत् किङ्करास्तेऽपि पृथक् विभाविताः कुरुष्व शम्भो ऋषिदेवमित्र। उत्पत्त्यद्वन्द्यशरणौरुक्लेशदुर्गान्तकोग्रव्यालाकृष्टे विषयमृगतृष्णात्मगेहो रुभारः। द्वन्द्वस्वप्रे खलमृगभये शोकधावेज्ञसार्ते पादौ शस्तौ शरणदकदायामि कामोपसृष्टः। भवाब्धितारं कटिवर्तिहस्तं स्वर्णाम्बरं रत्नकिरीटकुण्डलम् आलम्बिसूत्रोत्तममाल्यभूषितं नमाम्यहं वेङ्कटशैलनायकम्। जाम्बूनदाभं गुणिभिर्वरेण्यं वक्षस्थले दक्षकुचोर्ध्वभागे श्रीवत्सलक्ष्म्यङ्कितदिव्यरूपं श्रीवेङ्कटाधीशमहं प्रपद्ये। संस्थितं सुविमानान्तः विरिञ्चाद्यैश्च सेवितं चामरैर्व्यजनैश्चत्रैः शरदिन्दुमुखं भजे। भक्तानुकम्पी गरुडध्वजस्तत् स्कन्दं समारुह्य किरीटकुण्डली। पीताम्बरश्चारुसुमन्दहासः श्रीकौस्तुभश्चक्रवराभयाङ्कितः। सजयो विजयश्चैव दृश्यो दृश्यश्रुतो श्रुतः। सम्भाषणो भाषणश्च वाच्यो वाच्यो वृषो वृषः। त्वत्पादपद्मयुगलं श्रेयो निःसक्तमानसाः विसृज्योभयतः सङ्गं ब्रह्माद्या समुपासते। माहात्म्यं केन सन्दृश्यं रमाया रमणस्य ते यत्किञ्चित् द्रष्टुमिच्छामि मायिनो मायिनः शुभम्। सर्वप्राणिहृदावासं वासुदेवं जगद्धितम् शरण्याग्रं देवदेवं प्रधानपुरुषं भजे। नमो व्यक्ताय सूक्ष्माय परात्परतराय च
जगत्कारणकर्त्रे च साक्षिणे क्षयमूर्तये नमस्ते वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय निरुद्धाय योगीहृत्पद्मवासिने पंचभूतविसृष्टाय पंचमात्रात्मकाय च ज्ञानकर्मेन्द्रियेशाय हृषीकेशाय ते नमः विष्णवे वैष्णवेशाय जिष्णवे जयदायिने इष्टप्रदाय चेष्टाय कृष्णाय उत्कृष्टकर्मणे क्षराक्षरोत्तमायात स्वक्षरे साक्षराय च कुक्षिस्तपक्षिसङ्घाय क्षयाक्षयकराय ते नमो भवाय भावाय धीराय परमेष्टिने वीराय वीरवपुषे ऋषये परमात्मने नमो नारायणायात साधारणधराय च नमः समर्हणार्हाय धरणीधररूपिणे अच्युतायापि वन्द्यपदाय च हिरण्यगर्भगर्भाय नमः शिवशिवाय च स्कन्दाय शिविष्टाय सच्चिदानन्दरूपिणे कर्मज्ञाननिरूप्याय श्रुतिस्मृत्यालयाय ते यमाय नियमायात दानव्रतकराय च तपस्विने च तप्याय तापत्रयहराय च यज्ञाय विश्वाय सुमङ्गलाय सुतीर्थपादाय सुतारकाय प्रपन्नलोकानुगुणाय सम्भवे शुद्धाय शश्वद्गुणवर्ष्मणे नमः कर्मिणे कर्मलिप्ताय ज्ञानाय ज्ञानदायिने नित्यमुक्ताय हरये नित्यमुक्तिप्रदायिने शुद्धं वपुः परमयोगमतुल्यसौख्यं भूमिं द्युलोकमुत तत्त्वमतिं सुभक्तिं वैराग्यमन्यसुगुणान् बदकेषु दानशीलं दयोदयमहं शरणं प्रपद्ये सुलभं दुर्लभं वन्दे भगवन्तं सनातनम् सदसत्क्षेत्रगं विष्णुं मूर्तामूर्तं शुभाशुभं गोविन्दं गोगणातीतं कल्मषमकल्मषं प्रतिकल्पे कल्पतरुं सर्वार्थकल्पकं दुष्टभावप्रमत्तो वा नामाद्युच्चारको हि यः ब्रह्महत्यादिपापानि दहत्येव न चान्यथा अज्ञानादथवा दम्भात् पुण्यश्लोकस्य नामते यो वदेत् तानि नश्यन्ति तूलराशिर्यथा नलात् क्षुधितो दुःखितश्रान्तः त्वन्नाम यदि संस्मरेत् तस्य दुःखानि सर्वाणि नश्यन्ति क्षणमात्रतः सर्वाण्यशुभदातानि दुरितौघानि यानि च तानि सर्वाणि लभते मत्तस्त्वं विस्मृतो यदि न तीर्थयात्रा न च दानयज्ञौ व्रतं तपो नार्चनमन्यदैवम् यत् श्रीनिवासस्य च नाम कीर्तनं तदेव सर्वार्थसुवृष्टिकारणम् यात्रा यज्ञा व्रता धर्मा दानान्यन्यान्यसङ्ख्यया तव नाम स्मृतेर्भक्त्या कलां नार्हन्ति षोडशीम् अहो भाग्यं विष्णुनामानुवर्तिनाम् तेषां दूरो याम्यलोकः स्वर्गो मोक्षश्च तत्फलम्
शक्यते अजामिळो मृत्युपाशात् मुक्तो वैकुण्ठगो यतः अयमेव महाधर्मो नराणां तारकस्मृतः विष्णु सदा भक्तियोगः तन्नामग्रहणादिभिः नैको जामिल एव पापजलधिं सन्तीर्णवान्नामतः प्रह्लादोऽपि गजेन्द्रपूर्वबहवो दुःखाम्बुदेस्तारिताः यन्नामस्मरणामृतोऽम्बुधि निमग्नोऽध्यापि गौरीपतिः यत् ध्याने निरता प्रजापतिमुखा प्राप्ता महावैभवम् यन्नामते सर्वजगद्दुरन्तदुष्कर्मशैलां च बहून् भिनत्ति स सर्वशक्ते स हि विश्वरूप प्रसीद मामनिरुक्तात्मशक्ते अनुग्रहार्थं भजतां पदब्जम् अनामरूपस्त्वगुणोऽख्यजन्म नामानि रूपाणि गुणान् क्रियाश्च जन्मानि गृह्णासि समां प्रसीद जन्मादिविर्जने मोहानुग्रहावधिकारतः करोषि साम्प्रतं भूयोऽनुग्रहस्तु भवेन्मयि दयापाङ्गलमो भूयात् इहामुत्रेष्टवर्षणः अन्यथा नात्र सन्देह इति चित्ते सुनिश्चितम् ॐ नमो वेङ्कटेशाय पुरुषाय महात्मने महानुभावाय महामायिने मेयकर्मणे नाम्नैव भाव्यं खलु सर्वरक्षणं मायाविनो विश्वकुटुम्बिनस्ते स्थलेषु दुर्गेषु जलेषु केषु गर्भेष्वरण्येषु च कैतवेषु महाविपत्सु त्वन्नामस्मरणे तद्विनाशनम् बहुसम्पत्सु त्वन्नाम विस्मृतौ तद्विनाशनम् तस्मात् त्वन्नामसक्तोऽहं सर्वदा त्वदनुग्रहात् त्वत्प्रेरितस्त्वदीयत्वात् मत्पुण्यं त्वद्दयाबलात् न कदाचित् भयं मेऽस्ति दिव्यनामरतो यतः तथापि ते कृपालेशलेशोऽस्तु मय्यहो श्रीसचित्रं चरित्रं ते न जाने बहुदुष्कृतिः सर्वज्ञमेकदा किं वा वदे त्वां कृपयावमाम् नाम्ना महागौगः निस्तेन देहकृतो शुचिः तं दृष्ट्वा प्रीयसे विष्णो ततः सत्कर्मसङ्ग्रहः कर्मणा ज्ञानसिद्धिश्च तेन प्रीतिस्तवाद्भुता अपरोक्षमगर्भश्च मुक्तिरानन्दवर्धनम् गोदानकन्यादानादि पृथिवीरेणुसङ्ख्यया दुर्भिक्षे जाह्नवीतीरे प्रत्यहं कोटिभोजनम् त्वन्नामस्मरणे तुल्यं नाम माहात्म्यमीदृशम् तस्मान्नाम स्मृतिः शुद्धा सुलभा पुरुषार्थदा लोकोत्तरस्त्वयं मार्गः प्रजानामकुतो भयः यत्र भक्तिवशाद् विष्णो नाम स्मृतिपरायणाः येनैकदा विष्णुपदाब्जयुग्मे समर्पितं चित्तमनन्यबुद्ध्या यमोऽपि तद्धूतगणाः सपासाः पश्यन्त्यघौगाश्रयमप्यहो नहि इति श्रीमदादित्यपुराणे